ओंकारबिंदुसंयुक्तं नित्यं ध्यायन्ति योगिनां कामदं मोक्षदं तुभ्यं ओंकाराय नमो नमः। गुरुब्रह्मा गुरुर्विष्णु गुरुदेवो महेश्वर गुरु साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। अखण्डमण्डलाकारं व्याप्तं येन चराचरं तत्पदं दर्शितं येन तस्मै श्रीगुरवे नमः। ध्यानमूलं गुरोर्मूर्ति पूजामूलं गुरोर्पदं मन्त्रमूलं गुरोर्वाक्यं मोक्षमूलं गुरोर्कृपा। मन्नाथ श्री जगन्नाथ मद्गुरु श्री जगद्गुरु मदात्मा सर्वभूतात्मा तस्मै श्री गुरवे नमः। जंदारु ब्रह्ममूर्ति प्रणवतनुधरं सर्ववेदान्तसारं भक्तानां कल्पवृक्ष भवजलतरणी सर्वतत्त्वानुतत्त्वं योगिनां हंसतत्त्वं हरिहरनमितं श्रीपति वैष्णवानां शैवानां भैरवश्च पशुपति परमशक्तितत्त्वं च शाक्तं बौद्धानां बुद्धसाक्षात् ऋषभजतिवर जैनसिद्धान्तसारं तं देव पातु नित्यं कलिकलुषहरं नीलशैलाजिनाथम्। अथ श्रीमद्भागवत महापुराण पंचम स्कंध द्वाविंशोऽध्यायः। भिन्न भिन्न ग्रहंकर स्थिति और गति वर्णना। नारायणं नमस्कृत्यं नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। मूकं करोति वाचालं पङ्गुं लङ्घयते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवं। निगमकल्पतरोर्गलितं फलं सुखमुखातमृतं द्रवसंयुतं पिबतं भागवतं रसमालयं मुहुरहो रसिका भुवि भावुकाः। राजोवाच जतेदद्भगवत आदित्यस्य मेरुं ध्रुवं च प्रदक्षिणेन परिक्रामतो राशिनामभिमुखं प्रचलितं च अप्रदक्षिणं भगवतोपवर्णितम् अमुमुस्य वयं कथम् अनुमिमीमम् इति। स होवाच यथा कुलालचक्रेण भ्रमता सह भ्रमतां तदाश्रयाणां पिपीलिकादीनां गतिरन्यैव प्रदेशान्तरेष्वप्युपलभ्य मानत्वादेवं नक्षत्रराशिभिरुपलक्षितेन कालचक्रेण ध्रुवं मेरुं च प्रदक्षिणेन परिधावता सह परिधावमानानां तत् आश्रयाणां सूर्यादीनां ग्रहाणां गतिरन्यैव नक्षत्रान्तरे राश्यान्तरे च उपलभ्यमानत्वात्। स एष भगवान् आदिपुरुष एव साक्षात् नारायणलोकानां स्वस्तय आत्मानं त्रयमयं कर्मविशुद्धिनिमित्तं कविभिरपि च वेदेन विजिज्ञास्यमानो द्वादशधा विभज्य षट्सु वसन्तादिषु ऋतुषु यथोपजस्मृत गुणान् विदधाति। तमेतम् इह पुरुषाश्रया विद्यया वर्णाश्रमाचारुणपथा उच्चावचैः कर्मभिराम्नायतैः योगवितानैश्च श्रद्धया यजन्तोऽञ्जसा श्रेयः समधिगच्छन्ति। अथ स एष आत्मा लोकानां द्याव्या पृथिव्योऽन्तरेण नभो वलयश्च कालचक्रगतो द्वादशमासान् भुङ्क्ते राशिसंज्ञान् संवत्सरावयान् मासः पक्षद्वयं दिवानक्तं चेति सपादर्घ्यद्वयम् उपविशन्ति यावता षष्ठमंशं भुञ्जित स वै ऋतुरित्युपदिश्यते संवत्सरा अवयवः। अथ च यावतार्धेन
नभोभित्थं प्रचरति तं कालमयनम् अचक्षते। अथ च यावन् भूमण्डलं सह द्याव्या पृथिव्योर्मण्डलाभ्यां कार्श्येन सह भुञ्जित तं कालं संवत्सरं परिवत्सरं मीडावत्सरम् अनुवत्सरं वत्सरम् इति भानुर्मान्द्य शीघ्रं समगतिभिः समामनन्ति। एवं चंद्रमा अर्क गभस्तिभ्य उपरिष्टाल्लक्ष्य योजनत उपलभ्यमानोर्कस्य संवत्सरभुक्तिं पक्षाभ्यां मासभुक्तिं सपादर्ख्याभ्यां दिनैनैव पक्षभुक्तिम् अग्रचारी द्रुततरगमनो भुङ्क्ते। अथ च अपूर्यमाणाभिश्च कलाभिरमुराणां क्षीयमाणाभिश्च कलाभिः पितॄणां अहोरात्राणि पूर्वापक्षापरपक्षाभ्यां वितन्वानः सर्वजीवनिवः प्राणो जीवश्चैकमेकं नक्षत्रं त्रिंशतामुहूर्तैर्भुङ्क्ते। ज एष षोडशकलः पुरुषो भगवान् मनोमयोन्मयोमृतमयो देवो पितृमनुष्य भूत पशुपक्षी सरीसृप विरुधां प्राणाप्यायनशीलत्वात् सर्वमय इति वर्णयन्ति। तत उपरिष्टात् त्रिलक्षयोजनोतो नक्षत्राणि मेरुं दक्षिणेनैव कालायन ईश्वरयोजितानि सहाभिजिताष्टाविंशतिः। तत उपरिष्टादूषणा 2,00,000 उपलभ्यते पुरतः पश्चात् सहैव बार्कस्य शीघ्र मान्द्य साम्याभिगतिभिर्अर्कवच्चरति लोकानां नित्यदानुकूल एव प्रायेण वर्षयोंस्कारेण अनुमीयते स वृष्टिविष्टम्भ ग्रहोपशमनः। उषनुषा बुधो व्याख्यातस्त उपरिष्टात् 2,00,000 बुध सोमसुत उपलभ्यमानः प्रायेण शुभकृत् ददार्कात् व्यतिरिच्येत तदा ते वाताभ्रप्रायाणां वृष्ट्यादि भवमासं सते। अत ऊर्ध्वमङ्गारं कोऽपि योजनलक्षद्वितीय उपलभ्यमानो स्त्रीभिः पक्षैरेकैकशो राशीन् द्वादशान् भुङ्क्ते। यदि न वक्रेणाभिर्वर्तते प्रायेण शुभग्रहो संस। तत उपरिष्टात् 2,00,000 भगवान् बृहस्पतिरेकैकस्मिन् राशौ परिवत्सरं चरति। यदि न वक्र स्यात् प्रायेणानुकूलो ब्राह्मणकुलस्य। तत उपरिष्टात् योजनलक्षद्वयात् प्रतीयमानः शनैश्चर एकैकस्मिन् राशौ 30 मासान् विलम्बमानः सर्वानैपानुपर्येतु तावद्भिरनुवत्सरैः प्रायेण हि सर्वेषां शान्तिकरः। तत उत्तरस्मादृशय 11,00,000 उपलभ्यन्ते य एव लोकानां समनुभावयन्तो भगवतो विष्णुर्यत्परमं पदं प्रदक्षिणं प्रक्रमन्ति। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां पंचमस्कन्धे ज्योतिश्चक्रवर्णने 22 भीमस्यापि ऋणे भङ्गो मुनेऽपि मतिभ्रमं यदि शुद्धम् अशुद्धं वा मम दोष न विद्यते। श्रीकृष्णार्पणमस्तु श्रीकृष्णार्पणमस्तु श्रीकृष्णार्पणमस्तु।